श्रीस्यात् नवै ब्राह्मणे श्रीरमदैति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगो राजन्यः तथा हास्य ब्रह्मणा च क्षत्रेण चोभयतः श्रीः परिगृहीता भवति तदाहुः यद्भवति वा गायेताम् अपास्माद्राष्ट्रङ्ग्रामेर् न वै ब्राह्मणे राष्ट्रमूरमद इति यदा खलु वै राजा कामयने अथ ब्राह्मणम् जिनाति दिवा ब्राह्मणो गायेत् नक्तगो राजन्यः ब्रह्मणो वै रूपमहः क्षत्रस्य रात्रिः तथा हास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रम् परिगृहीतम् भवति इत्यददा इत्ययजथा इत्यपजैरि ब्राह्मणो गायेत् इष्टापूर्तम् वै ब्राह्मणस्य इष्टापूर्तेनैवैनगोस समर्थयति इत्यजिना इत्ययुध्यथा इत्यमुगो सङ्ग्राममहन्निति राजन्यः युद्धम् वैराजन्यस्य युद्धेनैवैनगोस समर्थयति अभ्युत्ता वा एतस्यर्तव इत्याहुः योऽश्वमेधेन यजत इति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट् संवद्यन्ते षड्वा ऋतवः अर्थो नैवास्मै कल्पयतः ताभ्यागोसग्नस्थायाम् अनोयुक्ते च शते च ददाति शतायुः पुरुषश्चेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
తలేయా మరువక తిరుగురోయి మట్టుదేరి పరగ దేవతలెల్ల పడలికైయున్న పరగ దేవతలెల్ల పడలికైయున్నారు ఇరువంక చంద్ర సూర్యులు ఎదురు భేరి ఓ ఎనదయ్యా ఒకసారి